हरि ओम् नमः सर्वेभ्यः। रघुवंशस्य 12 सर्गस्य अध्ययनम् अद्य प्रारभामहे। प्रारम्भे मङ्गलाचरणम्। वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। रघुवंशस्य 12 सर्गस्य अध्ययनम् अद्य प्रभृति प्रारभ्यते। तत्र आदिमाः 5 श्लोकाः, एते 5 श्लोकाः अत्र स्थापिताः सन्ति। आदौ एकवारम् एतान् श्लोकान् पठामि। भवन्तः सर्वे अपि इच्छन्ति चेत् म्यूट् कृत्वा पठितुम् अर्हन्ति। निर्विष्टविषयस्नेहः सदशान्तमुपेयिवान् आसीदासन्न निर्वाणः प्रदीपार्चिरिवोषसि तं कर्णमूलमागत्य रामे श्रीर्न्यस्यतामिति कैकयीशङ्कये वाह फलितच्छद्मनाजरा सा पौरान् पौरकान्तस्य रामस्याभ्युदयश्रुतिः प्रत्येकं ह्लादयाञ्चक्रे कुल्येवोद्यानपादपान् तस्याभिषेकसम्भारं कल्पितं क्रूरनिश्चया दूषयामास कैकेयी शोकोष्णैः पार्थिवाश्रुभिः सा किलाश्वासिता चण्डी भर्त्रा तत्संश्रुतौ वरौ उद्ववामेन्द्रसिक्ता भूर्बिलमग्ना विवारगौ। इदानीम् एतेषां सर्वेषां श्लोकानां क्रमेण अर्थम्, अन्वयं, भावं, प्रतिपदार्थं च पश्यामः। रघुवंशस्य 12 सर्गस्य प्रथमः श्लोकः। निर्विष्टविषयस्नेहः सदशान्तमुपेयिवान् आसीदासन्न निर्वाणः प्रदीपार्चिरिवोषसि। सर्वप्रथमम् आदौ पदच्छेदं पश्यामः। निर्विष्टविषयस्नेहः इति एकः शब्दः अस्ति, समस्तपदमस्ति। सः दशान्तम् उपेयिवान्। आसीद् आसन्न निर्वाणः, समस्तपदमस्ति। आसन्न निर्वाणः प्रदीपार्चिरिवोषसि, तत्र एकं समस्तपदं वर्तते। प्रदीप अर्चिः इव उषसि, अनेन प्रकारेण अत्र पदच्छेदः कृतः अस्ति। इदानीम् अस्य श्लोकस्य कः आशयः इति चेत् अस्मिन् श्लोके दशरथस्य वर्णनं कृतं वर्तते। अत्र 4 पादाः सन्ति। प्रत्येकं पादे दशरथस्य एकं विशेषणं दत्तमस्ति। इत्युक्ते निर्विष्टविषयस्नेहः दशरथः, सः दशान्तम् उपेयिवान् दशरथः, आसीदासन्न निर्वाणः दशरथः, प्रदीपार्चिरिवोषसि दशरथः। क्रमेण पश्यामः। तत्र आदौ द्वितीयं पादं सः दशान्तम् उपेयिवान् इति पादम् आदौ पश्यामः। उपेयिवान् इत्युक्ते प्राप्तवान्। अत्र पश्यन्तु, उपेयिवान् इति शब्दः क्तवतु प्रत्ययान्तः अस्ति इति भासते। गतवान्, पीतवान्, प्राप्तवान् एतादृशः अयं क्तवतु प्रत्ययान्तः अस्ति इति भासते, परन्तु तादृशं नास्ति। उपेयिवान् इत्यत्र उप इति उपसर्गः, टाइपिंग मिस्टेक् अस्ति, उप सम्पूर्णः पकारः, उप इति उपसर्गः, इण इति धातुः, तथा च क्वसु इति कश्चन कृत् प्रत्ययः तत्र विद्यते। पाणिनेः सूत्रम् उपेयिवान् नाश्वान् नूचानश्च इति दत्तमस्ति। सूत्रस्य अध्ययनम् इदानीं नापेक्षते, अतः तत् त्यजामः। परन्तु उप उपसर्गपूर्वकः इण धातुः, तस्मात् क्वसु इति प्रत्ययः अयं कृत् प्रत्ययः अस्ति। अस्य प्रत्ययस्य योजनेन उपेयिवस् इति सकारान्तः शब्दः सिद्ध्यति। यथा विद्वान् विद्वांसौ विद्वांसः, नो चेत् श्रेयान् श्रेयांसौ श्रेयांसः, तथैव उपेयिवान् उपेयिवांसौ उपेयिवांसः इति सकारान्तः उपेयिवान् इति शब्दः सिद्ध्यति। प्राप्तवान्, ऑब्टेन्ड, रीच्ड इति अर्थः। कः प्राप्तवान्? दशरथः प्राप्तवान्।
अतः सः इत्युक्ते दशरथः किम् उपेयिवान् इत्युक्ते किं प्राप्तवान्, दशान्तं प्राप्तवान्। किं नाम दशान्तं, दशायाः अन्तः इति दशान्तः। दशा इत्युक्ते शरीरस्य अवस्थाः, शैशवं शिशु अवस्था, बाल्यावस्था, तारुण्यावस्था, प्रौढ अवस्था तथा च वृद्धावस्था, एताः सर्वाः शरीरस्य अवस्थाः दशा इति नाम्ना ज्ञायन्ते। एतासु सर्वासु दशासु अन्तिमा दशा, शरीरस्य अन्तिमा अवस्था इत्युक्ते वार्धक्यं, तं वार्धक्यं सः दशरथः प्राप्तवान् इत्युक्ते इदानीं दशरथः वृद्धः जातः। पूर्वस्मिन् सर्गे इत्युक्ते एकादशे सर्गे अन्ते तत्र श्रवणकुमारस्य पितरौ दशरथं शापं दत्तवन्तौ इति कथा अस्ति। तदनन्तरं दशरथेन पुत्रकामेष्टि यज्ञः अक्रियत। तदनन्तरं तस्य सन्ततिः चत्वारः पुत्राः बभूवुः इति सर्वा कथा तत्र वर्णिता अस्ति। वृद्धावस्थायाम् एव सः सर्वान् पुत्रान् अपि प्राप्तवान्, अतः तस्यैव अत्र वर्णनं कृतमस्ति। सः दशरथः अन्तिमां दशाम् इत्युक्ते वार्धक्यं प्राप्तवान्। अतः द्वितीयः खण्डः, द्वितीयः पादः, सः दशान्तम् उपेयिवान्। अस्य कः अर्थः? सः इत्युक्ते दशरथः दशान्तम् इत्युक्ते वार्धक्यं प्राप्तवान्। तत्र कश्चन व्याकरणविषयः अपि अस्ति। दशान्तम् इत्यस्य स्थाने दशान्तस्य इति वस्तुतः भवेत्, परन्तु तत्र षष्ठ्याः निषेधः भवति, अतः तत्र कर्मणि द्वितीया इति सूत्रेण द्वितीया एव विधीयते, परन्तु सः विषयः इदानीं त्यक्तुं शक्यते। अयं सर्वः द्वितीयस्य पादस्य आशयः अस्ति। इदानीं प्रथमं पादं पश्यामः। यथा मया उक्तं प्रत्येकस्मिन् पादे दशरथस्य एव वर्णनं कृतमस्ति। अतः कीदृशः दशरथः? दशान्तम् उपेयिवान् दशरथः इति अस्माभिः दृष्टं। पुनः कीदृशः दशरथः? निर्विष्टविषयस्नेहः दशरथः। अत्र समस्तपदमस्ति, त्रयः शब्दाः अत्र सन्ति, निर्विष्ट, विषय तथा स्नेह। क्रमेण पश्यामः। स्नेहः इत्युक्ते स्नेहयति, प्रीणयति मनुष्यम् इति स्नेहः। स्नेहः इति शब्दस्य कीदृशी व्याख्या दीयते? मनुष्यान् प्रीणयति, the one that pleases human beings, मनुष्यान् स्नेहयति सः स्नेहः। विषयः इत्यस्य कः अर्थः? विषयः इत्यस्य वस्तुतः बहवः अर्थाः सन्ति, परन्तु अत्र अस्मिन् श्लोके अस्मिन् सन्दर्भे प्रयुक्तः अर्थः अस्ति इन्द्रियग्राह्यपदार्थः। संस्कृते विषयसुखम् इति यद् वयं वदामः तस्मिन्नेव अर्थे अयं शब्दः अत्र प्रयुक्तः अस्ति। शब्दः इत्युक्ते कर्णाभ्यां ग्राह्यः पदार्थः, स्पर्शः इत्युक्ते त्वचाग्राह्यः पदार्थः, रूपं नेत्राभ्यां ग्राह्यः पदार्थः, रसः जिह्वया ग्राह्यः पदार्थः, गन्धः नासिकया ग्राह्यः पदार्थः। एतैः सर्वैः पदार्थैः मनुष्यः सुखम् अनुभवति। उत्तमं गीतं श्रुत्वा, उत्तमं स्पर्शम् अनुभूय, उत्तमम् अन्नं भुङ्क्त्वा रसस्य ग्रहणेन, उत्तमस्य गन्धस्य घ्राणेन, भिन्नैः प्रकारैः इत्युक्ते भिन्नैः विषयैः अयं मनुष्यः स्नेहं प्राप्नोति। अतः अत्र किमुच्यते? विषयस्नेहः इत्युक्ते शब्दः इत्येव प्रीणयति, स्पर्शः इत्येव प्रीणयति, रूपं प्रीणयति। अनेन प्रकारेण विषयः एव स्नेहः। अवधारणा पूर्वपद कर्मधारय समासः अस्ति। शब्दादय विषयाः ये मनुष्यं प्रीणयन्ति, all those things which
make a person content, satisfied, happy, he feels a sense of enjoyment, एते सर्वे विषयाः ते एव स्नेहाः। अवधारणा पूर्वपद कर्मधारय समासः अत्र वर्तते। विषयः एव स्नेहः इत्युक्ते शब्दादयः सर्वेपि विषयाः इति एव तस्य अर्थः। कीदृशाः विषयाः? ये मनुष्यं प्रीणयन्ति तादृशाः विषयाः। इदानीम् अग्रे पश्यन्तु। निर्विष्टः इत्युक्ते कः अर्थः? उपभुक्तः, enjoyed or fully experienced, अनुभूतः। निर उपसर्गपूर्वकः विष इति धातुः, तस्य क्त प्रत्ययान्तरूपं निर्विष्ट। निर्विष्ट इत्युक्ते fully enjoyed, उपभुक्तः, संपूर्णरूपेण अनुभूतः। अतः दशरथः कथम् आसीत्? निर्विष्टः विषयस्नेहः येन सह। This is a typing mistake. Dashratha had enjoyed all the senses or all the pleasures of the senses of the body. Nirvishtaha vishayasnehaha, नो चेत् बहुवचने वदामः निर्विष्टाः विषयस्नेहाः येन सह। दशरथः राजा आसीत्, सम्राट् आसीत्, सर्वप्रकारस्य सुखं तस्य समीपे नित्यम् अवश्यम् आसीत्। अतः बाल्यकालादेव सर्वस्यैव सुखस्य संपूर्णरूपेण भिन्न भिन्न प्रकारेण तेन अनुभवः स्वीकृतः, तेन तत् सुखम् उपभुक्तम्। इदानीं सः तस्मात् सुखात् अलिप्तः जातः। He has enjoyed everything. In English we say been there, done that. He has enjoyed everything and now he is content. He no more is involved, attached to those kind of sukhas. So nirvishtaha vishayasnehaha येन सह उपभुक्तं सर्वप्रकारस्य इन्द्रियसुखं येन सह। सः मनुष्यः येन सर्वप्रकारस्य इन्द्रियसुखम् उपभुक्तम् अस्ति, तादृशः मनुष्यः निर्विष्टविषयस्नेहः। दशरथस्य इदं द्वितीयं विशेषणम्। अतः प्रथमं विशेषणं कीदृशः दशरथः? वार्धक्यं प्राप्तवान् आसीत्। See how both of these are linked together. वार्धक्यं प्राप्तवान् आसीत्, बाल्यकालात् एव सर्वान् विषयान् सः भुक्तवान्, यथेच्छं भुक्तवान्। अतः इदानीम् एतेभ्यः सर्वेभ्यः विषयेभ्यः सः दूरः गतः, निर्विष्टः विषयस्नेहः येन सह तादृशः दशरथः। महोदय एकः प्रश्नः अस्ति। उपेयिवान् इत्यत्र स्त्रीलिङ्गे कथं भवति? ईकारान्तः भवति वा? अत्र उपेयिवस् इति सकारान्तः शब्दः अस्ति, तत्र स्त्रीलिङ्गे उपेयिवसि इति ईकारान्तः भवति। यथा श्रेयसी इति भवति तथैव उपेयिवसि इति भवति। धन्यवादः। नदी शब्दसदृशम्। अस्तु अग्रे गच्छामः। निर्विष्टविषयस्नेहः सदशान्तम् उपेयिवान्। तृतीयः खण्डः आसीद् आसन्न निर्वाणः। आसीत् इति क्रियापदम्। सर्वेषाम् अपि शब्दानां विषये निर्विष्टविषयस्नेहः आसीत्, दशान्तम् उपेयिवान् आसीत्, प्रदीपार्चिरिवोषसि आसीत्, एकमेव क्रियापदं सर्वत्र अन्वेति। अतः तृतीयं विशेषणं पुनः कीदृशः दशरथः? आसन्न निर्वाणः दशरथः। अत्रापि पदद्वयं वर्तते। आसन्नम् इत्युक्ते समीपं, निकटम्, अन्तिकं, क्लोज, नियर बाय। किम समीपम अस्ति? निर्वाणं समीपम अस्ति। See, everything links together. वार्धक्यं प्राप्तवान्, सर्वान् भोगान् संपूर्णरूपेण यथेच्छं भुक्तवान्, इदानीं तस्य मोक्षः समीपः आगतः। निर्वाण इति शब्दस्य बहवः अर्थाः सन्ति। मृत्युः इति एकः अर्थः, अन्तः इति द्वितीयः अर्थः,
मोक्षः इत्यपि अर्थः अस्ति। इदानीम् अस्मिन् श्लोके विशेषरूपेण मोक्षः इति अर्थः स्वीक्रियते। किमर्थं मोक्षः? पुनर्जन्म कदा भवति? तर्हि यदा अस्माकम् इच्छाः अतृप्ताः सन्ति, तासाम् इच्छानां भोगार्थं पुनर्जन्म भवति। परन्तु अत्र सः निर्विष्टविषयस्नेहः सम्पूर्णं विषयं भुक्तवान्, तस्य कापि इच्छा न अवशिष्टा, अतः तस्य पुनर्जन्म नास्ति, अतः सः मोक्षं प्राप्तवान् इति अत्र आशयः अस्ति। परन्तु मृत्युं प्राप्तवान्, जीवनस्य अन्तं प्राप्तवान् इत्युक्ते मृत्युसमीपं गतः, अन्तसमीपं गतः इति अर्थः स्वीक्रियते चेदपि दोषः नास्ति। अनेन प्रकारेण आसन्न निर्वाणः इत्युक्ते आसन्नं निर्वाणं यस्य सः, बहुव्रीहि समासः अस्ति, यस्य अन्तः, यस्य मृत्युः, यस्य मोक्षः आसन्नः इत्युक्ते निकटे आगतः, तादृशः दशरथः अत्र वर्णितः अस्ति। अतः कीदृशः दशरथः? आसन्न निर्वाणः दशरथः। अनेन प्रकारेण दशरथस्य त्रीणि विशेषणानि अस्माभिः दृष्टानि। दशान्तम् उपेयिवान् दशरथः इत्युक्ते वार्धक्यं प्राप्तवान् दशरथः, निर्विष्टविषयस्नेहः दशरथः इत्युक्ते सर्वान् भोगान् भुक्तवान् दशरथः, तथा च आसन्ननिर्वाणः दशरथः इत्युक्ते यस्य मोक्षः समीपे आगतः तादृशः दशरथः। एतानि त्रीणि विशेषणानि, एतानि त्रीणि पदानि उक्त्वा चतुर्थे पादे कालिदासः एकाम् उपमां ददाति। उपमा कालिदासस्य इति उच्यते। श्लोके श्लोके तत्र अस्माभिः उपमालङ्कारः कालिदासेन प्रयुक्तः द्रष्टुं शक्यते। अत्रापि प्रदीपार्चिः इव उषसि। कीदृशः दशरथः? प्रदीपार्चिः इव उषसि। एकवारं स्पष्टीकरोमि, तदनन्तरं पदार्थं पश्यामः। कश्चन दीपः अस्ति, भगवतः सकाशे रात्रौ तस्मिन् दीपे सम्पूर्णं तैलं संस्थाप्य तत्र सा वर्ति, दीपवर्ती, द कॉटन थ्रेड, तत् संस्थाप्य तस्य दीपस्य रात्रौ प्रज्वालनं भवति। प्रातःकाले किं भवति? सर्वं तैलं यथेच्छं भुक्त्वा इत्युक्ते पीत्वा इदानीं सः दीपः स्वस्य अन्तं प्राप्तवान्। A well-lit lamp comes to the end of the life by enjoying the oil throughout the night and by giving the light to the surroundings. Exactly तथैव अयं दशरथः तस्य सम्पूर्णं जन्म अन्यान् कृते प्रकाशं दत्तवान्, तथा च सर्वान् विषयान् भुक्तवान्। अन्ते इदानीम् अस्मिन् समये मोक्षस्य मृत्योः निकटे आगतः अस्ति। अनेन प्रकारेण अत्र दशरथस्य विषये इयम् उपमा दीयते। प्रदीपार्चिरिव उषसि। उषसि इत्युक्ते प्रातःकाले। सकारान्त नपुंसकलिङ्ग शब्दः अस्ति। पयः पयसि पयांसि, उषः उषसि उषांसि, तस्य सप्तमी एकवचनम् उषसि। प्रभाते, प्रातःकाले इति अर्थः। प्रदीपार्चिरिव, प्रदीप अर्चिः इव। प्रदीप इत्युक्ते दीपः, अर्चिः इत्युक्ते फ्लेम, ज्वाला। प्रदीपस्य ज्वाला सम्पूर्णां रात्रिं यावत् तैलं पीत्वा अग्रिमे दिने यथा आसन्न निर्वाणा भवति तथैव दशरथः इति आशयः। अर्चिः इत्युक्ते ज्वाला। तत्र अर्चि इति इकारान्त स्त्रीलिङ्ग शब्दः अपि अस्ति, नो चेत् अर्चिस् इति सकारान्त स्त्रीलिङ्ग शब्दः अपि अस्ति। कुत्रचित् अर्चिस् इति पुल्लिङ्ग शब्दः अपि स्वीक्रियते। किमर्थं स्वीक्रियते अनन्तरं वदिष्यामि, परन्तु इदानीम् अर्चि नो चेत् अर्चिस् इति शब्दद्वयम् अपि अत्र स्वीकर्तुं शक्यते। उभयोः प्रथमैकवचनम् अर्चिः इति अस्ति। प्रदीपस्य अर्चिः,
प्रदीपः इत्युक्ते प्रकृष्टः दीपः, नो चेत् प्रज्वलितः दीपः। केवलं दीपः अस्ति चेत् तत्र तस्य उपमा न दीयते। प्रज्वलितः दीपः तस्य अत्र उपमा दत्ता अस्ति। प्रज्वलितः दीपः, प्रकृष्टः दीपः, तस्य अर्चिः इत्युक्ते दीपशिखा। शिखा इत्युक्ते ज्वाला। दीपशिखा, दीपस्य ज्वाला, प्रदीपस्य अर्चिः, इयं प्रदीपार्चिः इव। अत्र प्रदीपार्चिः इव इत्यत्र व्याकरणस्य कस्यचन नियमस्य आधारेण नित्यसमासः क्रियते। इत्युक्ते प्रदीपार्चिः तथा इव इति विभागद्वयं तादृशं न करणीयम्। लेखनसमये प्रदीपार्चिरिव इत्येव लेखनीयं। कश्चन व्याकरणस्य नियमः अस्ति, तस्मिन् विषये इदानीम् अधिकं चिन्तनं नावश्यकं। केवलं लेखनसमये इदं स्मरन्तु, प्रदीपार्चिः इव उषसि तादृशं लिख्यते चेदपि विशेषः दोषः नास्ति। किमर्थमिति चेत् अयं व्याकरणस्य नियमः न सर्वैः अङ्गीक्रियते। केचन पण्डिताः एव एतादृशं नियमं स्वीकुर्वन्ति, अन्ये न स्वीकुर्वन्ति। परन्तु भवतां पुस्तके कथं लिखितमस्ति तेन प्रकारेण अहम् इदानीं पाठयामि। अतः प्रदीपार्चिरिव इति एकः शब्दः तत्र स्थापनीयः। प्रदीपार्चिरिव उषसि इति अत्र आशयः। अनेन प्रकारेण निर्विष्टविषयस्नेहः इति एकं पदं, दशान्तम् उपेयिवान् इति अपरं पदं, आसन्ननिर्वाणः इति तृतीयं पदं, प्रदीपार्चिरिवोषसि इति तूर्यं पदम् इत्येतैः चतुर्भिः पदैः दशरथस्य वर्णनम् अत्र कृतमस्ति। अयम् अन्वयः निर्विष्टविषयस्नेहः, दशान्तम् उपेयिवान् सः दशरथः, उषसि प्रदीपार्चिरिव आसन्ननिर्वाणः आसीत्। कः अर्थः? यथा दीपस्य ज्वाला सर्वं तैलं पीत्वा प्रातःकाले अन्तिम अवस्थायां ज्वलन्ती वर्तते, तथैव अयं दशरथः सर्वान् भोगान् भुक्त्वा वार्धक्यं प्राप्य मोक्षसमीपतां गतवान् आसीत् इति सामान्यः अर्थः। भवतां पुस्तके कः अर्थः दत्तः अस्ति सः अपि मया अत्र लिख्यते। इत्युक्ते भवन्तः सर्वे परीक्षार्थम् एतस्य अर्थस्य प्रयोगं कुर्वन्तु। श्लोकस्य आशयज्ञानार्थं, भावज्ञानार्थम् अत्र मध्ये लिखितस्य अर्थस्य साहाय्येन अवगमनं सुलभं भवेत्। परन्तु पुस्तके कः अर्थः, किं वाक्यं लिखितमस्ति? दशरथः नानाविधान् विषयोपभोगान् अनुभूय, टाइपिंग मिस्टेक, विषयोपभोगान् अनुभूय वार्धके, वार्धक्य इति अपि शब्दः, वार्धक इति अपि शब्दः, वार्धके निर्वाणोन्मुख इत्युक्ते द वन विच इज ऑन द वर्ज ऑफ एक्सटिंग्विशिंग, निर्वाणोन्मुख दीपज्वालेव। अत्रापि पश्यन्तु समासः नित्यः अस्ति, अतः दीपज्वाला इव इति नोच्यते। दीपज्वालेव प्रशान्तिकामः आसीत्। प्रशान्तिकामः इति शब्दः अत्र मूले श्लोके नास्ति, परन्तु तत्र विषयान् अनुभूय अटैचमेंट नास्ति चेत् शान्तताम् अनुभवति इति आशयः। अतः प्रशान्तिकामः अस्ति इति अत्र अर्थः दीयते। अस्यैव श्लोकस्य आधारेण परीक्षायां प्रश्नः एकः भवितुम् अर्हति, दशरथः कथम् आसीत् इति प्रश्नः। अत्र तस्य उत्तरं ससन्दर्भस्पष्टीकरणार्थम् अपि प्रदीपार्चिरिवोषसि इति उपमा स्पष्टीकरणार्थम् आगन्तुम् अर्हति। नो चेत् एकस्मिन् वर्षे आसीदासन्न निर्वाणः इति शब्दखण्डः इति पादः अपि तत्र ससन्दर्भं स्पष्टीक्रियताम् इत्यस्मिन् प्रश्ने पृष्टः आसीत्। इदानीं पश्यतु, अग्रे गच्छामः। Now here you will see the brilliance of Kalidasa. अत्र अस्य श्लोकस्य विषये अन्या अपि एका चर्चा अत्र प्रस्तुता अस्ति। इयं चर्चा भवतां पुस्तके न वर्तते। What I am going to tell you right now is not in your syllabus. It is not there for your exam. Just listen it, enjoy it,
appreciate the brilliance of Kalidasa and we will move on. इदानीं पश्यन्तु अस्मिन् श्लोके सर्वत्र श्लेषालङ्कारः अपि वर्तते। श्लेषः इत्युक्ते किम्? एकस्यैव शब्दस्य अर्थद्वयम्, तस्य श्लेषालङ्कारः इति नाम दत्तमस्ति। अत्रापि अनेनैव प्रकारेण अस्य श्लोकस्य सम्पूर्णरूपेण भिन्नः अर्थः अपि भवितुम् अर्हति। किमर्थं तादृशः अर्थः? अत्र सः इत्युक्ते दशरथः एव इति स्पष्टं नास्ति। पूर्वस्मात् सर्गात् तादृशः सन्दर्भः अत्र स्वीक्रियते, अतः अत्र सः इत्युक्ते दशरथः इति अस्माभिः स्वीक्रियते। तादृशं चिन्तनं कृत्वा अस्य श्लोकस्य अर्थः अस्माभिः प्रतिपद्यते। परन्तु अत्र सः इति शब्दः दशरथस्यैव विशेषणं भवेत् इति नावश्यकम्। अयं श्लोकः पृथग् रूपेण यदि स्वीकृत्य अस्य अध्ययनं क्रियते तर्हि अत्र भिन्नरूपेण अपि अस्य अर्थस्य बोधः भवितुम् अर्हति। कथमिति चेत् सः इति शब्दः अत्र प्रदीपार्चिः इत्यनेन सह अन्वेति। प्रदीपः लैम्प, नो चेत् प्रदीपार्चिः फ्लेम, उभयथा तत्र सन्दर्भः भवितुम् अर्हति। सामान्यरूपेण अर्थावगमनार्थं प्रदीपपक्षः इति वदामः। प्रदीपपक्षः इत्युक्ते अत्र दशरथस्य सम्बन्धः एव नास्ति, दशरथस्य निर्देशः एव नास्ति। अयं सम्पूर्णः श्लोकः केवलं दीपस्य विषये अस्ति इति आशयः। इदानीं पश्यन्तु, सः दीपः दशान्तम् उपेयिवान्। दीपः नो चेत् फ्लेम उभयथा भवितुम् अर्हति, परन्तु तत्र व्याख्याने मल्लिनाथेन दीपः इति निर्देशः कृतः अस्ति, अतः वयमपि तादृशमेव पश्यामः। दीपः दशान्तम् उपेयिवान्। Now here starts the magic. दशा इत्यस्य कोशे दीपवर्ती इत्युक्ते the thread at end of which the flame is there, the cotton thread which is put in the lamp, सा अपि दीपवर्ती अपि दशा इति नाम्ना एव ज्ञायते. If you open Amarakosha, you will see this. These are not like some random remote meanings. तादृशं नास्ति. कोशे एते सर्वे अर्थाः भवन्ति, भवन्तः द्रष्टुं शक्नुवन्ति. अतः दीपवर्ती इत्युक्ते दशा इत्युक्ते the cotton thread at end of which the flame is glowing. So saha इत्युक्ते दीपः नो चेत् फ्लेम दशान्तं प्राप्तवान् इत्युक्ते दीपवर्तेः अन्तिमं स्थलं प्राप्तवती ज्वाला, नो चेत् दीपः दीपवर्तेः अन्तिमं स्थलं प्राप्तवान्. So the lamp started glowing in the night. तथा उषसि प्रातःकाले किम् अभवत्? सा प्रायेण सकला दीपवर्ती ज्वलिता अभवत्. केवलं काचित् एव दीपवर्तिः अवशिष्टा इत्युक्ते दीपस्य ज्वाला तस्याः दीपवर्तेः अन्तिमं स्थलं प्राप्तवती. प्रदीपः इति पुल्लिङ्गे विधानं क्रियते चेत् सः प्रदीपः दशान्तम् इत्युक्ते दीपवर्तेः इत्युक्ते that cotton thread तस्य अन्तं प्राप्तवान् इति एकस्य पादस्य अर्थः. द्वितीयः पादः इत्युक्ते मूलश्लोकस्य प्रथमः पादः निर्विष्टविषयस्नेहः. स्नेहः इत्युक्ते तैलम्. In fact, this is a very well known meaning in Sanskrit. स्नेहः इत्युक्ते तैलम्. विषयः इति शब्दस्य अन्यः अपि एकः अर्थः अस्ति देशः इति. पाणिनेः एकं सूत्रमेव विषयो देशे इति तद्धितप्रकरणे एकं सूत्रं वर्तते. विषय इति शब्दस्य अनेके अर्थाः सन्ति, तेषु अन्यतमः अर्थः अस्ति देशः, प्रदेशः. स्नेहः इत्युक्ते ऑयल, तैलं. स्निग्ध इति शब्दः स्नेह इत्यस्मात् एव आगतः. घी, ऑयल इत्येते स्निग्धपदार्थाः इति वदामः. स्नेहः इत्युक्ते तैलम् इति तत्र मूलः शब्दः.
विषयः इत्युक्ते देशः, अतः विषयस्नेहः इत्युक्ते देश इत्युक्ते कंट्री इति न, प्रदेश स्थलम्, अतः विषयस्नेहः इत्युक्ते स्वप्रदेशस्य तैलम्। स्वप्रदेशस्य इत्युक्ते दीपवर्तिः, द कॉटन थ्रेड, यत्र विद्यते तत्र विद्यमानं तैलम् इत्युक्ते दीपे विद्यमानं तैलम्। अतः विषयस्नेहः इत्युक्ते दीपे विद्यमानं तैलम्। तत्र दशरथः इत्यस्मिन् पक्षे किम् आसीत्? विषयस्नेहः इत्युक्ते शब्दादयः इन्द्रियग्राह्याः विषयाः। अत्र किमस्ति? विषयस्नेहः इत्युक्ते दीपे विद्यमानं तैलम्। स्नेहः इत्युक्ते तैलं, विषयः इत्युक्ते स्थलं, स्थानं, प्रदेशः। एतत् सर्वदा स्मरन्तु, संस्कृते देशः इत्युक्ते भारतदेशः, अमेरिकादेशः इति नास्ति। इत्युक्ते सः अपि अर्थः भवितुम् अर्हति, परन्तु देश इत्यस्य अर्थः स्थलम् इति अस्ति। अतः स्वस्थले विद्यमानं तैलं, दीपे विद्यमानं तैलम् इति विषयस्नेहः। निर्विष्टः इत्युक्ते उपभुक्तः, एन्जॉयड, अस्मिन् संदर्भे पीतः इति। अतः निर्विष्टः इत्युक्ते पीतः विषयस्नेहः। दीपस्य ज्वाला दीपे विद्यमानं सर्वमपि तैलं पीतवती। So the lamp was ignited in the night. संपूर्णां रात्रिं यावत् तत्र विद्यमानं सकलं तैलं तया अर्च्या, तया दीपज्वालया पीतम्। अतः निर्विष्ट विषयस्नेहः, अर्चिः पुल्लिङ्गे अपि भवति यथा मया उक्तं, नो चेत् दीपः। स्वस्मिन् विद्यमानं सर्वं तैलं येन पीतं सः निर्विष्ट विषयस्नेहः दीपः। सः दशान्तम् उपेयवान् इत्युक्ते दीपवर्तेः अन्तिमं स्थलं प्राप्तवान् दीपः। आसन्न निर्वाणः, निर्वाणः इत्यस्य अर्थः शमनम्, एक्स्टिंग्विशिंग इति अपि अस्ति। पुनः एकवारं पाणिनेः सूत्रमस्ति, निर्वाणो वाते। When a lamp stops glowing because of the natural causes, natural cause in the sense suddenly air blow comes and the lamp stops glowing, that's not acceptable. The natural process, when the oil ends and therefore the lamp ceases to burn, that context तत्र निर्वाण इति शब्दः प्रयुक्तुं शक्यते। अतः मृत्युः, लोपः इत्युक्ते शमनम् इति अपि अर्थः अत्र अस्माभिः स्वीकर्तुं शक्यते। निर्वाणः इत्युक्ते शमनम्, अतः आसन्न इत्युक्ते समीपः। सः प्रदीपार्चिः आसन्न निर्वाणः आसीत् इत्युक्ते तस्य दीपस्य ज्वालायाः शमनकालः निकटः आगतः। अनेन प्रकारेण प्रदीपस्य पक्षे अपि, दशरथस्य पक्षे तु सम्पूर्णस्य श्लोकस्य अर्थः स्वीक्रियते एव, परन्तु प्रदीपस्य पक्षे अपि अस्य श्लोकस्य अर्थविधानं भवितुम् अर्हति। प्रदीपार्चिः उषसि, in the morning the lamp निर्विष्ट विषयस्नेहः इत्युक्ते सर्वं तैलं पीतवान्, दशान्तमुपेयवान्, दीपवर्तेः अन्तिमं स्थलं प्राप्तवान्, आसन्न निर्वाणः इव। There is that iva hanging, you can bring it back to asanna nirvanaha. Asanna nirvanaha iva, as if it is now going to get extinguished. Asanna nirvanaha iva asit. इति प्रदीपस्य पक्षे अपि अस्य श्लोकस्य अन्वयः अर्थः भवितुम् अर्हति। रघुवंशस्य 12 सर्गस्य सन्दर्भेण तु दशरथस्य विषये एव स्वीक्रियते, परन्तु स्टैंड अलोन तादृशः एव श्लोकः स्वीक्रियते चेत् उभयथा तस्य अन्वयः अस्माभिः कर्तुं शक्यते इति अत्र आशयः। अस्य प्रदीपस्य पक्षस्य वर्णनं भवतां पुस्तके अभ्यासक्रमे नास्ति, केवलं मल्लिनाथेन तस्य वर्णनं कृतमस्ति, अतः मया अपि अत्र अयं विषयः स्पष्टीकृतः। मुख्यरूपेण परीक्षार्थं तु सः इत्युक्ते दशरथः इत्यस्मिन् एव पक्षे अस्य श्लोकस्य अर्थः लेखनीयः। रघुवंशस्य 12 सर्गस्य द्वितीयः श्लोकः।
तं कर्णमूलमागत्य रामे श्रीर्न्यस्यतामिति कैकेयी शङ्कयेवाह फलितच्छद्मना जरा। इदानीम् अस्य श्लोकस्य आशयः अस्ति, सः दशरथः वृद्धः जातः, अतः जरा इत्युक्ते वार्धक्यं तं दशरथम् उक्तवत् इत्युक्ते जरा उक्तवती। See the brilliance of Kalidasa. The old age is speaking to Dasharatha. किं वदति? रामस्य राज्याभिषेकं करोतु इति वदति इति आशयः। पदच्छेदः अयं, तं कर्णमूलमागत्य. The old age did not announce it publicly through an Akashvani or global announcement. Karnamulamagatya told him in his ears. Karnamulamagatya Rame Shrihi Nyasyatam. Nyasyatam ityukte samsthapyatam. Put the Rajalakshmi in feet of Rama or put the Rajalakshmi within the adhikara of Rama. Rame Shrihi Nyasyatam. कैकयी शङ्कयेवाह समस्तपदमस्ति, कैकयी शङ्कया इव आह फलितच्छद्मना जरा इति अत्र पदच्छेदः। प्रतिपदं पश्यामः। जरा इत्यनेन प्रारभामहे। जरा इत्युक्ते वार्धक्यं, refers back to the previous shloka. दशान्तम् उपेयिवान् इत्युक्ते वार्धक्यं प्राप्तवान्। इदानीं तदेव वार्धक्यं दशरथेन सह किंचित वदति। जरा इत्युक्ते वार्धक्यं दशान्तः। जरा किं करोति? कैकयी शङ्कया इव आह। आह इत्युक्ते ब्रवीति, वदति। आह इति लट् लकारस्य रूपमस्ति, लङ् लकारस्य रूपं नास्ति। प्रायेण बहवः छात्राः तत्र आह इत्युक्ते अवदत् इति चिन्तयन्ति, परन्तु आह इत्यस्य अर्थः वदति इति अस्ति। नो चेत् यदि अवदत् इति अर्थः स्वीकरणीयः तर्हि आह इति एकम् अव्ययमस्ति इति स्वीक्रियते। परन्तु ब्रूधातोः आह इति किं रूपम् इति चेत् लट् लकारस्य प्रथमपुरुषैकवचनस्य इदं रूपम् आह इत्युक्ते ब्रवीति। जरा आह। किम् आह? किं वदति? रामे श्रीः न्यस्यताम्। अयं द्वितीयः पादः। जरा आह रामे श्रीः न्यस्यताम्। श्रीः इत्युक्ते राजलक्ष्मीः, राजवैभवम्। न्यस्यताम् इत्युक्ते संस्थाप्यताम्, अधिक्रियताम्, गिव द राइट्स ऑफ राजवैभव टू रामा। नी उपसर्ग पूर्वकः अस क्षेपणे टू थ्रो इति धातुः। तत्र कर्मणि लोट् लकारस्य प्रथमपुरुषे एकवचनं न्यस्यताम्। यकारः अस्ति नी प्लस अस प्लस य प्लस ताम्। न्यस्यताम्, भवतान्यस्यताम्, त्वयान्यस्यताम् इति आशयः। निधीयताम्, संस्थाप्यताम्, नियोज्यताम्, अधिक्रियताम्। रामे श्रीः संस्थाप्यताम् इति आशयः। कः अवदत्? वार्धक्यं, नो चेत् जरा अवदत्। जरा वदति, वदति इति श्लोके, परन्तु सामान्यरूपेण आह इत्यस्य अव्ययात्मकः अर्थः स्वीक्रियते चेत् अवदत्, श्लोके ब्रवीति इति अर्थः स्वीक्रियते चेदपि दोषः नास्ति। किम् आह? रामे श्रीः न्यस्यताम् इति आह। न्यसति इत्युक्ते अधिकरोति, नियोजयति। हे राजन्, रामे राजलक्ष्मीं नियोजयतु इत्युक्ते इदानीं रामस्य राज्याभिषेकं करोतु इति जरा वदति इति जरा आह इति अत्र आशयः। जरा रामे श्रीः न्यस्यताम् इति आह। किमर्थम् आह? Wasn't it obvious that now he is old and he will anyway crown Rama? कैकयी शङ्कया आह। जरायाः मनसि कैकय्याः विषये भयम् आसीत्, शङ्का, डाउट इति अर्थः, परन्तु अत्र अस्मिन् सन्दर्भे भयम् इति अर्थः स्वीक्रियते।
कैकेय्याः विषये तस्याः मनसि प्रायेण भयम् आसीत्। कीदृशं भयं? रामं त्यक्त्वा भरतस्यैव राज्याभिषेकः भवेत् इति कैकेयी प्रार्थयेत्। एतादृशस्य भयस्य प्रभावेण, एतादृशस्य भयस्य कारणात् सा जरा दशरथम् इदं वदति यत् यथाशक्यं झटिति रामे श्रीः नश्यताम्। जरायाः मनसि कैकेयी विषयकं भयम् उत्पन्नं। तेन भयेन इव सा दशरथम् आह। कैकेयी शङ्कया इव, as if it had a doubt. So technically speaking, Jara having a doubt in its mind and so on is all Kavi Kalpana. So as if it had a doubt, so it rushed. Iti ashayah. Kaikai Shankaya iva Jara tam ityukte Dasharatham Rame Shrihi Nyasyatam iti aho. Two more words are remaining. Karna Moolamagatya and Palitachadmana. Very beautiful representation by Kalidasa. Drishyatam. Jara katham ah. How did the old age tell this to Rama? Palita chadmana karnamoolam agatya ah. What a brilliant composition by Kalidasa. Palita chadmana means in the disguise, in the vesha of white hairs. Because of the old age, the hairs were white. In those days, kings used to have long hairs. So one of those hairs or a few of those white hairs from the head, they extended all the way up to the base of the ears. So karnamulam agatya, palita ityukte shukla keshaha, chadma ityukte veshaha, disguise. Shukla keshanam veshe karnamulam agatya. What a beautiful way of explaining. The old age approached Dasharatha through the white hairs that were reaching his ears, and it murmured into his ears that now you do the coronation of Rama. Jara katham aha palitachhadmana karnamulam. This is a typing mistake. There must be a ts plus ch. Tugagamaha nityaha asti. Palitachhadmana karnamulam agatya aha. Karnamulam ityukte karnayoho mulam षष्ठी तत्पुरुषः. पलितः इत्युक्ते शुक्लकेशः. केवलं शुक्लः इति न, शुक्लकेशः. White hairs iti palita. Chadma ityukte mishram, disguise. Chadyate swarupam anena. Chadyate means cover up. Swarupam, moolam rupam yena chadyate. The original form gets covered and new form appears. Basically disguise, appearing as a in a different form. Iti chadma, mishram, disguise. Chalaha iti api tatra प्रतिशब्दाः दीयन्ते. स्वस्य मूलरूपं येन दृग्गोचरं न भवति तादृशम् अन्यद्रूपं छद्म नाम्ना निर्दिश्यते. तादृशस्य पलितस्य छद्मना. छद्मन् इति नकारान्तशब्दः, तस्य तृतीया एकवचन छद्मना. कर्णमूलं, कर्णयोः मूलं पलितछद्मना कर्णमूलम् आगत्य जरा वदति. जरा शुक्लकेशस्य व्याजेन, शुक्लकेशस्य रूपेण, शुक्लकेशस्य मिश्रेण कर्णमूलमागत्य इदं वदति. किं वदति? रामे श्रीः न्यस्यताम्. अतः अत्र अन्वयः कथं भवितुमर्हति? जरा इत्युक्ते वार्धक्यं. कैकेयी शङ्कया इव, कैकेय्याः भयः मनसि आसीत् तथैव पलितछद्मना शुक्लकेशस्य रूपेण कर्णमूलम् आगत्य तम् इत्युक्ते दशरथं वदति रामे श्रीः न्यस्यताम्. जरा कैकेय्याः भयेन इव, as if it was afraid because of Kaikeyi. शुक्लकेशानां रूपेण कर्णमूलम् आगत्य दशरथम् अवोचत्
रामस्य राज्याभिषेकं करोतु इति। भवतां पुस्तके कीदृशः अर्थः कस्मिन् वाक्ये दत्तः अस्ति तदपि पश्यन्तु। वृद्धावस्था शुक्लकेशव्याजेन कैकयीशङ्कया दशरथस्य कर्णान्तिकम् उपेत्य रामे राज्यं निधीयताम् इति रहस्यम् उवाच। अर्थात् इन अदर वर्ड्स अर्थात् वृद्धः दशरथः रामस्य यौवराज्य अभिषेकाय अचिन्तयत् इति भावः। अनेन प्रकारेण अत्र रघुवंशस्य 12 सर्गस्य द्वितीयः श्लोकः समाप्तः। पलितच्छद्मना इति बहुव्रीहिः वा महोदय? जरायाः विशेषणं न पलितानां छद्मनां शुक्लकेशानां रूपेण. Didn't I write that? I should have written that. पलितानां छद्म कि कस्य वेषः अस्ति? पलितस्य इत्युक्ते शुक्लकेशस्य वेषः, अतः पलितानां छद्म। अस्तु, परन्तु तद् तु जरायाः विशेषणं भवति खलु? जरायाः विशेषणं नास्ति। जरा इति प्रथमायां, पलितछद्मना इति तृतीयायां। छद्मन् इति नकारान्तनपुंसकलिङ्गः शब्दः, छद्म छद्मनि छद्मानि, तत्र तृतीया एकवचन पलितछद्मना। करणमस्ति, व्याजेन वृपेण आह इति वदति इति आशयः। महोदय, आह इति अव्ययमस्ति चेत् अवदत् इति अर्थः वा? तत्र किमस्ति, आह इत्यस्य अवदत् इति अर्थः उचितः भाति। तादृशः अर्थः करणीयः चेत् आह इति अव्ययं स्वीकरणीयमेव। तिङन्तं स्वीक्रियते चेत् तत्र अवदत् इति भूतकाले अर्थः न भवितुमर्हति। अतः वस्तुतः तु अत्र अर्थः कः, वदति इति वर्तमानकाले अर्थः। परन्तु इदानीम् अयम् इतिहासः किल, वदति इत्यस्य स्थाने अवदत् इति प्रायेण उचिततरम्। तर्हि तस्य समाधानं कथं करणीयम् इति चेत् अव्ययरूपेण स्वीक्रियते। उपसर्गतिङन्तरूपाः निपाताः इति कश्चन नियमः अस्ति। तिङन्तसदृशः एव अयम् अव्ययवाचकः शब्दः इति उच्यते। परन्तु अत्र श्लोके वदति इति ट्रान्स्लेशन् क्रियते चेदपि दोषाय नास्ति। मया केवलम् इदमेव उच्यते, आह इत्यस्य अर्थः क्रियापदरूपेण वदति इति, अव्ययरूपेण अवदत् इति। अस्तु, प्रश्नाः न सन्ति चेत् समापयामः। पुनरेकवारम् अग्रिमगुरुवासरे I completed only 2 shlokas. Let's see. The first one was bigger because it had double interpretation. The remaining shlokas would be faster. So agrima saptahe punarekvaram milamah. As far as possible, I'll make the video available in a day or two. Please watch the video, make your notes. Don't delay it till March because we have 104 shlokas in Raghuvamsha. So we say, right, jalabindu nipatena kramashah puryate ghataha. A shloka by shloka will not take much time. It will take only 10 minutes for you to revise one shloka. But if you delay everything and say I will do everything in February, then suddenly 104 shlokas will be there in front of you. So don't delay. One shloka a day. You have like 5 days till next Thursday, 6 days. So 1 or 2 days you can definitely spend for 2 shlokas. Try to memorize them. I mean, memorization is not required for your exam, but memorize. It's always worth memorizing Kalidasa's work, some part of it. So try memorizing just the 2 shlokas are here, and we will resume with the third one in the next class. समापयामः। वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ।